नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। 50 वर्षात् परम् आर्टेमिस् द्वितीयः इति विमानपेडकं मनुष्यैः साकं भूमेः परितलात् चन्द्रमण्डलं प्रति प्रेषितम् अस्ति। बुधवारे प्रातःकाले 6:35 समये एव नासा संघेन चरित्रपरं विक्षेपणं कृतम् अस्ति। जॉन केनेडी व्योमकेन्द्रात् एव अस्य विमानपेडकस्य विक्षेपणम् आसीत्। 72 वर्षात् परं मनुष्यस्य प्रथम चन्द्रग्रहयात्रा भवति एषा। चन्द्रमण्डलं परितः सञ्चार्य दशमे दिने दौत्यसङ्घः शान्तसमुद्रे प्रत्यागच्छेत्। अमेरिकादेशीयः रेस् वैस्मान्, विक्टर् ग्लोवर्, क्रिस्टीना कोप्, केनडा देशीयः जेरमी हान्सन् च पर्यवेक्षकसङ्घे सन्ति। पश्चिमेष्या संघर्षपश्चात्तले रष्या राष्ट्रात् क्रूड् ओइल्, पेट्रोलियं, डीसेल् प्रभृति तैलानाम् आयातानि वर्धितरूपैः एव कुर्वन्ति। मार्च् मासस्य 31 दिनं यावत् रष्या राष्ट्र तैलानाम् आगमनं बृहद्रूपेण प्रवर्धते इति भारत रष्या संघः न्यवेदयत्। आहत्य 5.55 कोटि डिप्पा तैलानि भारतराष्ट्रे आयातानि सन्ति। फेब्रुवरी मासम् अपेक्षया मार्च् मासे 1.9% वर्धना एव रेखाङ्किता अस्ति। होर्मुस् जलमार्गेण तैलवितरणं विफले जाते सति एव परिहाररीत्या रष्या राष्ट्र तैलवितरणस्य आयातं वर्धयति। अस्य उपरोधं च तात्कालिकरीत्या अमेरिका राष्ट्रेण स्थगितं च। धन्यवादः।